नारायणाय ओम सौः सूर्यादित्यं श्रीं ह्रीं क्लीं ऐं ओं ईं क्लीं श्रवणभः स्वाहा ओं ह्राः मो अहं द्विषतेरथं ह्रः ओं भास्कराय नमः ओं नमो नारायणाय ओं सौः सूर्यादित्यं श्रीं ह्रीं क्लीं ऐं ओं ईं क्लीं श्रवणभः स्वाहा ह्रां ह्रीं जलज्योतिर्नमः आरोहणतुलाञ्जलिं ह्रीं ह्रां ओं मित्ररविभ्यां नमः हरिहरब्रह्मात्मपत्नी सौज्ञ छायाउषासमेव श्री सूर्यनारायण परब्रह्मणे नमः आत्मप्रदक्षिण नमस्कारान् समर्पयामि ओं नमो नारायणाय ओं सौः सूर्यादित्यं श्रीं ह्रीं क्लीं ऐं ओं ईं क्लीं श्रवणभः स्वाहा ओं ह्रूं ह्रैं रुद्रोगं नमः सूर्य हरिमाञ्चरास्य ह्रैं ह्रूं भो सूर्यभानु